एसोसिएशन भवन नाम ते अमुक पूजा सहितम रामायण पूजनम सहितम श्री विक्रम समते 2079 मन्वंतरे अमुख पक्षे शुक्ल पक्षे अमुख मासे महामंगल मासे चैत्र मासे अमुख तिथि चतुर्थी अमुख वासरे मंगलवार वासरे सायंकाल वेला अमुक नक्षत्र लगन योग सहितम सुमुहूर्ते अमुक यजमान नाम से परिवार सहितम नाम बोलो अमुक गोत्र से परिवार सहितम कश्यप गोत्र से अमुक नाम शर्मा नामे पंडित सुशील गोसाई नाम से नंदीघोष प्राप्त कामना मंगल प्राप्त हर्ष भी प्राप्त समृद्ध विधि फल प्राप्ति धन लाभ यश लाभ संतान लाभ प्राप्त वैर प्राज्य सुख संपत्ति व्यतीत हेतु मनोकामना हितार्थे अमुक पूजा सहितम स्थापित देवी देवता पुण्यम गणपति बाबा गौरी मिया त्रिदेव पुण्यम कलश देव नवग्रह पुण्यम श्री सीता लक्ष्मण भरत शत्रुघ्न हनुमत समेत श्री रामचंद्राय पुण्यम राधा पुष्पम भगवान पुण्यम सहितम रामायण महारानी पूजनम एवं रामायण कथा श्रवणम अहम संकल्प करीष्ये। फूल चढ़ाया दो बीच में दिया जल लीजिए, दिया का आगे फूल रख दीजिए। ओम महालक्ष्मी नमस्तुभ्यं नमस्तुभ्यं सुरेश्वरी। ओम अग्निर्ज्योतिर्ज्योतिरग्नि स्व सूर्य वर्चो ज्योति वर्चो सूर्य ज्योति ज्योति सूर्य स्व। लेकिन अगरबत्ती हुई है वहाँ ऐसे करो। वनस्पतिताम उत्तमार्घम सर्वदेवानां धूपम प्रतिगृहातम दीपम समर्पयामि। ओम नमो परमात्मने नमः। फूल ले लो, धरती माता से प्रार्थना कर लो। ओम भूरसि भूमिरसि देत्रसि विश्वधा विश्व से गुण से धरती विजयति महान पृथ्वी लोका समस्तार सुखनार भवन्तु। ओम या देवी सर्वभूतेषु निरूपणे संसिद्धता नमस्तत्सै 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 नमो नमः। ऊपर देख लो। जपाक्षुं साकाशं महात्म दिवाकरम ओम ह्रीं सूर्यनं सायंकाल देवता चंद्रमा देवताय नमः। ओम गुरुर्ब्रह्मा गुरुर्विष्णु गुरुदेवा महेश्वर गुरुर् साक्षात् पारब्रह्म तस्मै श्री गुरुवे नमः। सद्गुरुदेवाय नमः। माता पितृ गुरुभयो नमः। नमो परमात्मने नमो नमः। ओम गणन्त्वा गणपतिं गवामे प्रियनन्त्वा प्रीतिं गवामे निधिनन्त्वा निधुतिं गवामे वसुं अहं जानि गर्दमा जाति गर्दं स्वस्ति न निर्विस्तरवः स्वस्ति न पूषा विश्ववेद स्वस्ति न शास्त्रनेमि स्वस्ति न बृहस्पति ददातु विष्णुराज्ञं सप्तश्री विष्णु सोरस विष्णु धोरस विष्णु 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 वेतो आग्नि देवता सूर्य देवता चंद्रमा देवता वसु देवता रुद्र देवता आदि देवता मरुद देवता विष्णु देवता बृहस्पति इंद्र देवता वरुण देवताय नमः। ओम सर्व शांति करा भवन्तु। ओम विश्वानि देवासि तद्वतानि परा सुवा यद् वर्णतन्यया सुवा। ओम श्रीमन्महागणाधिपति लक्ष्मी नारायण विनुमा महेश्वर विनुपाणि हिरण्यगर्भ कुंद्रा विनु मातृ देवता कुल देवता ग्राम देवता स्थान देवता विनु वास्तु देवता विनु श्री चरण कमल भयनम इति स्वस्ति वाचम पूजनम माहं करीष्ये। ओम नमो ब्राह्मणे देवाय गो ब्राह्मणे जगद्धाता गोविंदाय कृष्णाय नमः। ओम स्वस्ति न सर्वः स्वस्ति न पूषा विश्ववेदा स्वस्ति न शास्त्रनेमि स्वस्ति नो बृहस्पतिर्ददातु। भगवान का है गणपति बाबा से प्रार्थना कर लो, किस तरह का बाधा सब बाधा दूर करना। ओम गजाननं भूतगणादि सेवितं कपिजमुफल चारु भक्षणं महत्तं शोक विनाशकारकं नमामि विघ्नेश्वरं। पादुपङ्कजं वक्तुण्य महाकाय सूर्यकोटि समप्रभा निर्विघ्नं कुरु मे देवा सर्वकार्येषु सर्वदा। ओम भूर्भुवस्सुः बुद्धि सहिताय गणाधिपतये नमः। ओम स्थापित देवताय पूजयामि करिष्यामि। ओम अर्घं पादं गंगाजल स्नानं पुनर्जलाचमनीयम्। ओम श्री परमात्मने श्री गणपतये नमः। ओम श्री खंजनम देवी गंधम सूत्रे चंद्रम तिलकम समर्पयामि। ओम श्री गौरी पुत्राय गणेशाय नमः। माला कितना है जी के नाम पे माला जी के नाम पे। ओम श्री गौरी पुत्राय गणेशाय नमः। नैवेद्यम नैवेद्यामि। बीच में गणेश जी का आगे रखो, ठीक। और एक लड्डू उठाओ। ओम मोदकर्पणम समर्पयामि। ओम हविषं पायसाचा सुकुसम नानाविधनं सन्नो वेदनम। ओम श्री परमात्मने नमः। नैवेद्य नैवेद्यामि। ओम गंगा जलाचमनीं गंगा च यमुना च गोदावरी सरस्वती नर्मदा कावेरी जलाचमनीं कुरु मे देवाय नमः। ओम इलाकपूरं सहितं ताम्बूलफल पुण्यफलं समर्पयामि। लवंगम इलायची अर्पणम। ओम नमो परमात्मने। ओम श्री गौरी पुत्राय गणेशाय नमः। पैसा रखो थोड़ा, कोई नहीं। ओम दक्षिणादान हिरणागर हेम बीजो वास्तु अनंत फल पुण्यदमत शांति परीक्षणम पदो भवा सर्वै पाप हरो भव पूर्णात् करो मनोरथम। ओम सुकुचे कपिलो गजनद नमोदर विघ्नो विनाशो ध्रुव केतु गदाक्षो वाचन गजानन द्वास्तानामानि विद्यारंभे विहाचा परवेश निर्गमे संग्राम संकटे चेना विनस्ते ना जायते। ओम वक्रतुंडे महाकाय सूर्य कोटि समप्रभा निर्विघ्नं कुरु मे देवा सर्वकार्येषु सर्वदा। ओम विघ्नेश्वराय वरदाय लंबोदराय संकलाय जगद्धिताय नागनाथाय सूर्यभूताय गौरीसुताय गणनाथ नमोस्तुते। घंटी बाबा की जय। ठीक है, गौरी मैया का ध्यान करो। तुम इधर खड़ा हो जाओ, इधर ला पूजा तुम करो, उधर ला ऊपर ले। दुर्गा मैया का ध्यान करो। ओम सर्व मंगल मांगल्ये शिवे सर्वार्थ साधिके त्र्यंबके गौरी नारायणी नमोस्तुते। जयंती मंगला काली भद्रकाली कपालिनी दुर्गा क्षमा शिव धात्री स्वाहा स्वधा नमोस्तुते। या देवी सर्वभूतेषु मातृरूपिणी शक्ति रूपिणी संस्थिता नमस्तस्यै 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 नमो नमः। आवाहयामि स्थापित पूजनं समर्पयामि। पानी। ओम अर्घम पाद्यम गंगा जल स्नानम अम्बे जगदम्बे महागौरी माताये नमः। ओम श्री खंजनम दिव्य गंधम सुसुरे चंदनम तिलकम समर्पयामि। इसके बाद में प्रसाद ले लो। ओम नैवेद्य नैवेद्यामि ऋतुफलम अखंड फलमिदं फलं मया देवं स्थातं पुरुषबलवता भरतु जन्मनि जन्मनि पुनर्जल्लाचुनिं गंगा च यमुना च गोदावरी सरस्वती नर्मदा कावेरी जल्लाचुन्यं कुरु मे देवाय नमः। अष्टम शुक्रं ताम्बूलफल पुण्यफलं लवंगम इलायची सहितम ओम दक्षिणादानं मंत्र पुष्पं समर्पयामि। ओम अम्बे जगदम्बे माताय नमः। या देवी सर्वभूतेषु मातृरूपिणी संस्थिता नमस्तस्यै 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 नमो नमः। जयंती मंगला काली भद्रकाली कपालिनी दुर्गा क्षमा शिवधात्री स्वाहा नमोस्तुते। ब्रह्म जगदम्बे मैया की जय। शंकर भोले भगवान का नमन माला लास्ट में सबके लगे देख पहले, ठीक है, ठीक है। ओम नागेंद्राय त्रिलोचनाय भस्मांग रंगाय निद्राय सुधाय दिगंबराय तस्मै नाकराय। ओम नमः शिवाय, ओम नमः शिवाय, ओम नमः शिवाय। ओम सदा शंभुआय भोलेनाथाय नाथाय नमः। नमः शिवाय च नमः च नमः शंकराय च महेश्वराय च नमः शिवाय च शिवतराय च। ओम खंडजलं दिव्य तिलकं समर्पयामि। ओम नैवेद्यं नैवेद्यामि ऋतुफलम अखंडफलमिदं फलं मया देवम्। ओम नैवेद्य नैवेद्यामि। ओम श्री परमात्मने नमः। सदा शंभुआय भोलेनाथाय नाथाय नमः। ओम त्र्यंबके यामहे सुगंधिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। ओम नागेंद्राय निद्राय सुधाय दिगंबराय तस्मै नाथाय सदा शंभुआय भोलेनाथाय नाथाय नमः। सत्कोटि नमस्कारं कुरु मे देवाय नमः। दक्षिणादानं ओम हिरण्यागर हेतु वास्तुनं फल पुण्यदमत् शांति प्रदीक्षणं पद भवा सर्वे पापहरो भव पूर्णात् करो मनोरथम। ओम सदा शंभुआय भोलेनाथाय नाथाय नमः। ठीक है, चल उधर भैया खड़ा हो जाओ। गणपति बाबा, अरे कृष्ण भगवान के। ओम गोपकुमाराय नमः। वसुदेवं सुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं श्रीकृष्णं वन्दे जगत गुरुभयो नमः। ओम राधा कृष्णाय। पुरुषोत्तमाय नमः। ॐ पुनर्जलात्मन्यम् ॐ अर्घं पादं गंगाजल स्नानम् श्री परमात्मने नमः। तिलकं समर्पयामि। खंजन्नं दिव्य गंधं सुश्रेष्ठ चंदनं तिलकं समर्पयामि। ॐ नैवेद्यं नावेद्यामि ऋतुफलम अखंडफलमिदं फलं मया देवम्। ॐ श्री राधा पुरुषोत्तमाय नमो नमः। ॐ नीलाकपूरं संयुक्तं कामफलं पुंगीफलं समर्पयामि। ॐ श्री राधा पुरुषोत्तमाय कृष्णाय गोविंदाय नमः। जगत बंधु ज्योति स्वरूप जिय की जानन हारे, हरियस मांगने आए हो दास प्रभु के द्वार। दुर्गा दुर्गति दूर करो, मंगल कर सब काज, मन मंदिर उज्जवल करो, कृपा करके आज। एक बार कृष्ण भैया लाल की जय। चलो बाबा हनुमान जी की शरण में। ॐ मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। ॐ हनुमते नमः। बलधामं हेमशरावधेयं मनुष्याणां विगणं सकल गुणानिधानं वानराणां धीशं रघुपति प्रिय भक्तं वात जातं नमामि। रघुपति प्रिय भक्तं वात जातं नमामि। अच्छा पैसा आने ना, एक एक कपड़ा पहने तो भी करेगा। ॐ अर्घं पाद्यं गंगाजल स्नानं पुनर्जलाचमनीयं ॐ नमो परमात्मने हनुमते नमः। ॐ श्री खलचंद्रम दिव्य गंधम सुश्रेष्ठ लालाते धार्यं लालते लालील से हरधर लाल लंगूरे व्रजते दानो दलन जय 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 कपीसूर। ॐ श्री हनुमते नमः। नैवेद्यं नाभ्यामि। ॐ श्री परमात्मने नमः। पुनर्जलाचमनीयम् ॐ नीलाकपूरं संयुक्तं ताम्रफल पुंगीफलं दुर्वादल सुकाण्डाय अर्पणं श्री परमात्मने नमः। दक्षिणादानं हिरण्यगर्भें बीजो। श्री गुरु चरण सरोज रजा निज मन मुकुर सुधार।